अथ श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम्। सुदर्शनचक्रराजः तेजोव्यूहो महाद्युतिः सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान् अनेकादित्यसङ्काशः प्रद्योज्ज्वालाभिरञ्जितः सौदामिनी सहस्राभः मणिकुण्डलशोभितः पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः हरान्तःकरणोद्भूत रोषभीषणविग्रहः हरिपाणिलसत्पद्मविहारारमनोहरः श्राकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः चतुर्दशसहस्रारः चतुर्वेदमयो नलः भक्ता चन्द्रमसज्ज्योतिः भवरोगविनाशकः रेफात्मको मकारश्च रक्षोऽसुग्रूषिताङ्गकः सर्वदैत्यग्रीवनाल विभेदनमहागजः भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मा विलोचनः नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः रक्तमाल्याम्बरधरो रक्तचन्दनरूषितः रजोगुणाकृतिः शूरो रक्षः कुलयमोपमः नित्यक्षेमकरः प्राज्ञः पाषण्डजनखण्डनः नारायणाज्ञानुवर्ती नैगमान्तः प्रकाशकः बलिनन्दनदोर्दण्ड खण्डनो विजयाकृतिः मित्रभावी सर्वमयो तमो विध्वंसकस्तथा रजःसत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृक् हरिमाया गुणोपेतो व्ययोक्षस्वरूपभाक् परमात्मा परञ्ज्योतिः पञ्चकृत्यपरायणः ज्ञानशक्तिबलैश्वर्य वीर्यतेजः प्रभामयः सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः जीवो गुरुहंसरूपः पञ्चाशत्पीठरूपकः मातृकामण्डलाध्यक्षो मधुध्वंसी मनोमयः बुद्धिरूपश्चित्तसाक्षी सारो हंसाक्षरद्वयः मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः स्रष्टा त्र्यास्पदः शुद्धः आधारचक्ररूपकः निरायुधो ह्यसंरम्भः सर्वायुधसमन्वितः ओंकाररूपी पूर्णात्मा आङ्कारासाध्यबन्धनः ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः क्लीङ्कारमोहनाकारो हुं फट् क्षोभणाकृतिः इन्द्रार्चितमनोवेगो धरणीभारनाशकः वीराराध्यो विश्वरूपः वैष्णवो विष्णुरूपकः सत्यव्रतः सत्यधरः सत्यधर्मानुषङ्गकः नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः। इति श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।